त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वा पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च आन्त्यरूपम् रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तचन्दनलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते प्रजात्परम् एवं ध्यायति यो नित्यं भोचं यच्च भव्यम् उतामृतत्वस्येषानः यदह्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वयक्रामत् शासनानसने अभि तस्माद् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पद्भ्यां भूमिमथो पुरः यत्पुरुं ग्रीष्म युध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसाज्ञात् सर्वहुतः सामान्यजज्ञिरे छन्दागुंसजज्ञिरे तस्मात् एते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैष्ट्रात् तथा लोकागो अकल्पयन् आदित्यवर्णं नमसः परस्तात् तमेवं विद्वान् अमृतयः भवति नान्यः पन्था विगिरवेनाय प्रजापतिश्चरति कर्म बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातात्तं इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ शून्यो नावृणीमहे तुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 तां पद्मिनीमीं शरणमहं प्रपद्येर्लक्ष्मीर्तिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां आवह जातवेदो लक्ष्मीमनः श्रियः पञ्चदशं च श्रीकामः सततं जपेत् तन्नो लक्ष्मी प्रचोदरदिशाशान्तिरग्निशान्तिरादित्यशान्तिश्चन्द्रमाशान्तिर्नक्षत्राणि चतुर्मे अस्तु शान्तिः नमः पञ्चामृताभिषेको अस्तु भवरसाभिषेको अस्तु अमृतो अस्तु गुरुदस्य त्वैष्यः पद्भ्यागं सूत्रो अजायत स्वामिने नमः साक्षात् देवदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि श्री विजय गणपति स्वामिने नमः मुखसौन्दर्यता सिद्ध्यर्थं ताम्बूलचर्वणं समस्त सन्मंगलानि भवन्तु नित्यश्रीरस्तु नित्य सन्मंगलानि भवन्तु श्री विजय गणपति सर्वं खल्विदं ब्रह्म साक्षादात्मासि नित्यं सर्वं जगति तन्त्वत्तो जायते सर्वं जगति तन्त्वैलयमेष्यति त्वं भूमिरापो नलो निलो नभः संस्कारान् समर्पयामि पूजां करिष्ये